नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणा रचितात् सारावली नामक ग्रन्थात् 18 अध्यायात् समुद्धृतः अष्टमः श्लोकः अहमत्र पठामि। भीरु प्रियसन्ध्यक्तः सोन्मादो वञ्जनेदि निपुणश्च उग्रः परान्नभोजी बुधेन्दुगुरुसूर्य रविपुत्रैः। अतः श्लोकस्य सारांशश्च कल्याणवर्मा ईदृश वर्णनं करोति। योगेस्मिन् जातः नरः भीरुः भवति, सः भीतः एव वर्तते, अस्य सर्वदा भयमस्ति, सः अधैर्यशाली भवति इत्यर्थः। पुनः सः प्रियसन्त्यक्तः, प्रियैः सम्यक् त्यक्तः भवति, स्वप्रियजनैः बान्धवैश्च सः उपेक्षितः एव वर्तते। पुनः सः सोन्मादो भवति, उन्मादेन सह वर्तते इति सोन्मादी, सः उन्मादी भवति इत्यर्थः। पुनः सः परेषां वञ्चने अत्यन्तं निपुणः भवति, परवञ्चने परेषां वञ्चने सः अत्यन्तं निपुणश्च भवति, सः परवञ्चनरतः भवति इत्यर्थः। पुनः सः उग्रः भवति, उग्रस्वभावयुक्तः भवति इत्यर्थः। पुनः सः परान्नभोजी भवति, परस्य अन्नं परान्नं, परान्नं भुनक्ति इति परान्नभोजी, सः याजयित्वा एव अस्य अन्नस्य मार्गः पश्यति इत्यर्थः। अत्र पञ्चग्रहाणां योगः सुयोगः न भवति, असमीचीनयोगः एव अत्र भवति। धन्यवादः।